अत्र उपस्थितेभ्यः मम विनीत प्रणाम। मम नाम सारिका, अहं विजन उच्च नाम विद्यालये सपत्नी कक्षायां पठामि। सर्वप्रथम सर्वेभ्यः स्वतंत्रता दिवसस्य हार्दिक शुभकामना। अधः वयं सर्वे अस्माकं भारतदेशस्य अष्ट सपत्नीं स्वतंत्रता दिनोत्सव आचर्यन्त। अतः अयं दिवसः स्वतंत्रता दिवस इति कथ्यते। स्वतंत्रता दिवस भारतीय प्रमुख राष्ट्रीय पर्व अस्ति। 1947 वर्षस्य अगस्त मासस्य 15 दिनाङ्के भारत गणराज्यं स्वतंत्रताम् अभवत्। स्वतंत्रता दिवस सर्वेभ्यः प्राणिभ्यः प्रिय भवति। अत एव वयं भारतीयाः इमम् उत्सवं प्रतिवर्ष सलासं समायोजयन्त। अतः अयं दिवसः स्वतंत्रता दिवस इति कथ्यते। स्वतंत्रता दिवस साहसस्य विजयस्य च प्रतीकम् अस्ति। अस्मिन् दिवसे राष्ट्रपति राष्ट्रं सम्बोधितवान्। देशस्य प्रधानमन्त्री रक्तदुर्गे त्रिवर्णध्वजम् आरोहति। स्वतंत्रता दिवसस्य सर्वेभ्यः प्राणिभ्यः साहसस्य विजयस्य च प्रतीकम् अस्ति। स्वतंत्रता दिवसः अस्मान् भावान् भारतीयान् भेदभावान्